नमो विश्वेश्वराय नमः। ॐ गणानात्वानं गणपतिगं आवामहे कवीं कवीनामुपमस्तमस्तमं यशराज्यं ब्राह्मणं ब्राह्मणस्पदानुशृण्वन्नतिस्पदासादनम्। ॐ इदं नमः स्वाहा। అందరూ కూడా వేయండి, మీరందరూ కూడా వేయండి. ఓం గణానాత్వానం గణపతిం ఆవామహే కవిం కవీనాముపమస్తమస్తమం జ్యేష్ఠరాజ్యం బ్రాహ్మణం బ్రాహ్మణస్పదానుశృण्वन्नतिस्పదాసాదనం। నమో నమః ఇదం నమః స్వాహా। ఓం గణానాత్వానం గణపతిం ఆవామహే కవిం కవీనాముపమస్తమస్తమం జ్యేష్ఠరాజ్యం బ్రాహ్మణం బ్రాహ్మణస్పదానుశృण्वन्नतिस्పదాసాదనం। इदं नमः स्वाहा। ॐ गणानात्वानं गणपतिं आवामहे कवीं कवीनामुपमस्तमस्तमं ज्येष्ठराज्यं ब्राह्मणं ब्राह्मणस्पदानुशृण्वन्नतिस्पदासादनम्। इदं नमः स्वाहा। ॐ गणानात्वानं गणपतिं आवामहे कवीं कवीनामुपमस्तमस्तमं ज्येष्ठराज्यं ब्राह्मणं ब्राह्मणस्पदानुशृण्वन्नतिस्पदासादनम्। इदं नमः स्वाहा। ओम चंडिकाय नमस्ते इदं देवारुद्राय इदं नमः स्वाहा। ओम चंडिकाय नमस्ते इदं देवारुद्राय इदं नमः स्वाहा। ओम चंडिकाय नमस्ते इदं देवारुद्राय इदं नमः स्वाहा। ओम ऐं क्लीं क्लीं चंडिकाय विद्महे श्री चंडिकाय देवताय नमः इदं नमः स्वाहा। ओम ऐं ह्रीं क्लीं चंडिकाय इदं नमः स्वाहा। ओम ऐं ह्रीं क्लीं चंडिकाय इदं नमः स्वाहा। ओम ऐं ह्रीं क्लीं चंडिकाय इदं नमः स्वाहा। ओम ज्ञानोध्यायितं देवारुद्रो रुद्राय विद्यायितं देवाय च इदं नमः स्वाहा। ओम ज्ञानोहितं देवारुद्राय इदं नमः स्वाहा। ओम कद्गीने शूलिने घोरागदिग्ने चक्रिणीतदाः इदं नमः स्वाहा। ओम कद्गीने शूलिने घोरागदिग्ने चक्रिणीतदाः